अच्छा। रम्यन्ते स्वामी चरण। नारायण ओम नमो नारायण। नारायण वर्मा। जनेभ्यः स्वतः संधातुं न शक्यते किम शिवम मुनि जी? नैव स्वामी चरण भवताम अच्छा, ये एकैकं कृत्वा अलाउ करणीयम्, एडमिट करणीयम्। जी स्वामी चरण। ओहो, ओ। आचार्य स्वामी चरण। ना ना नारायण। सब श्रवण। श्री गुरुभ्यो नमः। नारायण। अच्छा जी। गौरभ्यते सर्वे जनाः सम्प्राप्ताः। महिला दिनागता। किंचित शिवार्गमणि दीपिका विचार्यते। क्यों जी पंडित जी? जी स्वामी चरण। शिवार्गमणि दीपिकातः किमपि पठनीयं भवता। अद्य विलम्बः जातः। सप्तवादने समागतः। अर्धघटिकां यावत् पाठः चलेत्। च ततः इति सर्वचिदचिद्विशिष्ट चिदचिद्प्रपञ्चशरीरं ब्रह्म अविधीयते। ततो ब्रह्मस्वरूपत्वात् प्रपञ्चस्य द्वेषादि अविषयत्वात् इच्छान्त एव शान्त एव ब्रह्मोपासीत। तत्र ब्रह्मणः सर्वात्मकत्वात् स्वस्मिन् ये किं वर्तते भागवते तत् कथमाय कुप्येत्। यदि स्वदतिभिः यदि जिह्वा किं दश्यते तर्हि कथमाय कुप्येत्। है अपनः सर्वात्मकत्वात् ब्रह्मणः तत्र स्वपर सद्वितीयत्वाभावात् तत्र किमपि अशान्तं नास्ति, उद्वेगहेतुः नास्ति, अतएव शान्त तज्जला नित्युपासीत। सर्वं खल्विदं ब्रह्म शान्त तज्जला नित्युपासीत। सर्वं खल्विदं ब्रह्म ब्रह्मणः सर्वात्मकत्वम्।
किञ्चिदग्रे पठितुं शक्यते? बहिर्वा स्थितः? जी स्वामीचरण। जी स्वामीचरण। कुतः पठनीयमस्ति स्वामीचरण? सकल सदचिदचित प्रपंच प्रपंचात्मकत्वात् ब्रह्म सर्वरूपम ब्रह्म शब्दवाक्यम यथा। अच्छा, तत्र ब्रह्मणः सर्वकारणत्वहेतुना सर्वानुप्रवेशः तावत् सिद्ध्यति तत्सृष्ट्वा तदेवानुप्राविशद् इति श्रुतेः तत्सर्वनियन्त्रित्वं सिद्ध्यति। तो अन्तर्यामितया प्रविष्टः अन्तःप्रविष्टः शास्त्राजनानाम् इति श्रुतिः। भवतां ध्वनिः न आयाति शिवं मुनिः। जी वदामि स्वामीचरण। किं म्यूट् कृतं वा? वदामि स्वामीचरण, प्रणम्यन्ते स्वामीचरण। प्रणम्यन्ते स्वामीचरण। इदानीं श्रूयते वा? अच्छा अच्छा अच्छा। वो भी मेरी आवाज नहीं आ रही है क्या? आ रही। नारायण। प्रणम्यन्ते स्वामीचरण। इदानीं श्रूयते वा? वहाँ आवाज नहीं पहुंच रही। हाँ जी। अच्छा, भवतां वाणी यत्र श्रोतुं न शक्यते, मम वाणी किन्तु भवतादिभिः श्रोतुं शक्यते। एवं? जी स्वामी जी। इदानीं श्रूयते? श्रूयते स्वामीचरण। न श्रूयते। शिवं मुनिमावाहस्य ध्वनिरेव अत्र न प्राप्नोति। ओङ्कार। इदानीम् आगमिष्यति। इदानीं श्रोतुं शक्यते? नो जी, शिवं मुनिः। इदानीं सर्वेभ्यः श्रोतुं शक्यते न वा? जी स्वामीचरण, सम्यक् आयति भवतां। इदानीं श्रोतु किञ्चित् मन्दात्। इदानीं श्रूयते। स्वामीचरण
मम ध्वनिः तत्र श्रूयते न वा इति उच्यताम्। सः अन्यत्परिपण्टयाश्च भवतापि श्रोतुं शक्यते। तो शिवं मणिवाहकस्य यन्त्रे काचित् त्रुटिः प्रतीयते। इदानीं श्रूयते वा स्वामिचरणः? प्रणम्यन्ते स्वामिचरणः। तो तत्सृष्ट्वा तदेवानुप्राविशत् इति श्रुतिः। ब्रह्मणः सर्वकारणत्वेन घट मृत्तिकायाः उपादानादिवत् घटस्य मृत्तिका उपादानं तद्वत् ब्रह्मणः उपादानत्वेन सर्वात्मकत्वं भवत्येव। तत्र सर्वात्मकत्वे सति अपि सर्वनियन्त्रित्वम् अपि आगमिकाः इच्छन्ति। तत्सृष्ट्वा तदेवानुप्राविशत्। अग्रेपि यत् अन्तर्यामी ब्राह्मणे यः पृथिव्यामन्तरे सञ्चरन् तत्र सञ्चरन् इत्यत्र अन्तर्यामितया प्रविष्टः अन्तर्यामी एव भवति। अन्तः प्रविश्य नियमनं करोति इति अन्तर्यामी। कथं? जी। तो ततः सर्वशरीरत्वं सिद्ध्यति यः पृथिव्यां तिष्ठन् इत्यन्तर्यामी ब्राह्मणे नियम्यस्य पृथिव्यादेः सर्वस्यापि प्रपञ्चस्य नियन्त्रिशरीरत्व श्रवणात्। जनस्तु हेतुः सुखदुःखयोष्यति भवता अवधूत गीता इत्यस्मात् उदाहर्यते। जी भवतां भवतां संस्मरणात् तदेव जिह्वा दष्टः स्वदतिभिः तत् कथमाय कुप्येतीति वर्तते। जी जी ये सर्वं खल्विदं ब्रह्म शान्त तज्जलानित्युपासीत। तत्र शान्त इति पदस्य को अर्थः? शान्त इति पदेन श्रुत्या किमभिप्रेतम्? तो शान्त एव उपासीत। तत्र स्वपरभेदाव राहित्यात् तत्र अन्यत् किमपि नास्ति। तस्य कृते यत्र उदाहरणं मया प्रस्तुतं जी स्वामी। किमासीत्? ये अवधूतगीतायां द्वादश जगत्तु हेतुः सुखदुःखयोश्चेत् किमात्मनश्चात्र हि भौमयोस्तत् जिह्वां क्वचित् सन्दशति स्वदद्भिः तद्वेदनायां कथमाय। जिह्वां क्वचित् सन्दशते स्वदतिभिः तद्वेदनायां कथमाय। एवं सद्वितीयत्वाभावात् तत्र भवति ब्रह्मणाधिष्ठान अधिष्ठानत्वम् अत्र यद्यपि नास्ति तथापि ब्रह्मणः सर्वात्मकत्वात् सर्वं ब्रह्म तस्मिन् शान्त ब्रह्मवत् यः शान्त अर्थात् निस्तरङ्गतया अवस्थातुं समर्थः तस्य तेनैव उपासितव्यम्। तत्र उपासनादौ अपि बहु कामप्रयोगेन वर्तते। तन्मः इत्युपासीत महान् भवति। किं भवति? ब्रह्मणः परिमल इत्युपासीत म्रियन्ते अस्य द्विषन्तः उपासनायां। किन्तु यत्र स्वात्मा भेदेन अभ्युपगमः तत्र सुसंविदाकारतया स्वप्रकाशात्मतया यत् उपास्यः तद्भवति शान्त एव तत् तथा उपासितुं शक्नोति। अच्छा जी। इदमेव जगज्जन्मादिकारणत्व हेतुना परंपरया सिद्ध्यति सर्वशरीरत्वम् इह सर्वात्मत्वम् विवक्षितम्। इदञ्च सर्वमिदं ब्रह्म इति समानाधिकरणनिर्देशस्य तावद् उपपादकं भवत्येव। ब्रह्मणो विद्वान् ब्राह्मणो बृहस्पतिसवेन यजेत। तत्र ब्रह्मणः विद्वान् ब्राह्मणः बृहस्पतिसवेन यजेत इत्यत्र ब्रह्मशब्दस्य ब्राह्मणो विद्वान् ब्राह्मणो बृहस्पतिसवेन यजेत तत्र समानाधिकरण्य ब्राह्मणस्य बृहस्पतिसवे अधिकारात् इत्यादि लौकिकवैदिकव्यवहारेषु शरीरवाचिशब्दानां शरीरिपर्यन्तत्वदर्शनादिति भावः। ब्राह्मणः शरीरी ब्राह्मणो बृहस्पतिसवेन यजेत अस्ति। तत्र उक्तम् अन्यत्रापि शरीरवाचिनां शरीरिपर्यन्तत्वम् असिद्धम्। शरीरिवाचिनाम् अहं प्रतीतिरप्येषा कायादि शरीरादि अवसायिनी तथा अनुशासना भावात्। एवम् अनुशासनं न भवति। शरीरवाचिनां शरीरिपर्यन्तत्वम् अभ्यासः न भवति। एवमेव तत्र शरीरिपर्यन्तत्वं न सिद्ध्यति। लौकिकवैदिकव्यवहारयोः शरीरात्म
किञ्चिदग्रे पठ्यताम्। जी स्वामिचरण। शरीरवाचिनां शरीरपर्यन्तत्वम् असिद्धं तथा अनुशासनाभावात् लौकिकवैदिकव्यवहारयोः शरीरात्मभ्रमसिद्धार्थावलम्बनत्वोपपत्तेः अस्ति च भ्रमसिद्धार्थौ अवलम्बनो वैदिकव्यवहारः उत्ताना वै देवगवाः वहन्ति इत्यादिः तथा च पर्यायेण सुरनर वैदिकस्य उदाहरणम् उत्तानाव देवगवा वहन्ति और वैदिकस्य लौकिकस्य उदाहरणं भवति ये उत्तानगायाः नैषधचरित्रे यत् जी आसीत् तत् लौकिकम् उदाहरणम्। लौकिकम् उदाहरणम् आसीत् उत्तानगायाः और वैदिकम् उदाहरणं वर्तते उत्तानगा वै देवगवा वहन्ति। उत्तानगावै देवगवा वहन्ति। जी उत्तानगा वै देवगवा वहन्ति इत्यादिः तथा च पर्यायेण सुरनरतिः यागादि सर्वदेहेषु आत्मभ्रमवती जीव एव सर्वं खल्विदं ब्रह्म इत्ययं ब्रह्मसिद्ध सार्वात्म्यनिर्देश उपपद्यते न तु परब्रह्मणि सर्वशरीरकत्वमात्रवती तत्तद् आत्मभ्रमरहित इत्याशङ्क्याः यथा इति। स्वस्य स्वीयस्य स्वाभिज्ञेयस्य नीलस्य इत्यर्थः। त्यादेतत् गुणवचनेभ्यो मतु लोपो वक्तव्य इति व्याकरणानुसारा लुप्तं मतुवन्तो नीलशब्दो नीलम् उत्पलम् इति नीलविशिष्टद्रव्यपरः प्रयुज्यते न केवलः व्याकरणान् अनभिज्ञ व्याकरण अनभिज्ञानां तु गुणगुणिनोः अभेदभ्रमेण नीलशब्दस्य नीलविशिष्टे शक्तिभ्रमेण तत्र लाक्षणिकत्वाभिप्रायेण गुणगुणिनोः अभेदोपचारेण वा नीलम् उत्पलम् इति व्यवहार इति असिद्धं नीलशब्दस्य नीलविशिष्टद्रव्यवाचकत्वम्। घटस्य नीलं रूपं तद्वा यदेतद् आदित्यस्य लोहितं रूपम् इत्यादि लौकिकवैदिकप्रयोगानुसारेण नीलादिशब्दानां गुणमात्रशक्त्यवश्यं भावे तयैवोक्तरीतिभिः चरितार्थतया गुणविशिष्टे शक्त्यन्तरकल्पना योगात्। ननु तादृशेषु प्रयोगेषु विशिष्टशक्तानां नीलादिपदानां केवले गुणे लक्षणा अस्तु इति चेत् न तथापि अरुणा एकहायन्या गवा सोमं कृणाति इत्यत्र अरुणपदमुख्यवृत्त्यनुसारेण अरुणी विशिष्टद्रव्यस्य क्रयसाधनत्वापत्या तत्र गुणद्रव्ययोः प्रत्येकं तुल्यवत् क्रयसाधनत्वेन अन्वय इति पूर्वमीमांसक अग्रवादसिद्ध अरुणाधिकरणन्याय ननु अत्र पूर्वमीमांसकप्रवादसिद्धा अरुणाधिकन्यायविरोधापत्तिः। अरुणाधिकरणे अरुणयाः एकहायन्या गवा सोमं क्रीणाति। तत्र नीलादिपदानां केवले गुणे लक्षणा अस्तु इति चेत् न। यतोहि नीलादिपदं नीलोत्पलम् इत्यस्तं नीलं पदं स्वस्यापि वाचकं भवति और उत्पलस्यापि वाचकं भवति। तो एतेषां मते घटस्य नीलं रूपं यद्वा यदेतदादित्यस्य लोहितं रूपम् इत्यादि लौकिकवैदिकप्रयोगानुसारेण नीलादिशब्दानां गुणमात्रशक्त्यवश्यं भावे तथैव तया एव उक्तरीतिभिः चरितार्थतया गुणविशिष्टे शक्त्यन्तरकल्पनायोगात् तत्र गुणमात्रशक्त्यवशं भावित्वम् अवश्यं भावित्वे हेतुः किं गुणविशिष्टे कल्पनायाः अयोगः। योगनम् जी अत्र शङ्का उदेति तादृशेषु प्रयोगेषु विशिष्टशक्तानां नीलादिपदानां केवले गुणे लक्षणा अस्तु इति चेत् न। जी तथा सति अरुणया हेकायन्या अत्र ये अरुणन्यायः वर्तते। अरुणया हेकायन्या गवा सोमं कृणाति इत्यत्र अरुणा
आरुणापदमुख्यवृत्त्यनुसारेण अरुणी विशिष्टद्रव्यस्य क्रयसाधनत्वापत्या तत्र गुणद्रव्ययोः प्रत्येकं तुल्यवत् क्रयसाधनत्वेन अन्वय इति हम्म, पूर्वमीमांसकप्रवादसिद्ध अरुणाधिकरणन्यायविरोधापत्तेः। ननु पूर्वमीमांसकानां तथा प्रवादसद्भावेऽपि किञ्चित् द्रव्यगतम् आरुण्यं किञ्चिद् वर्णम् एकहायनीयद्रव्यं च क्रयसाधनम् इति न तेषां मतं, किन्तु शब्दान्वयवेलायां गुणद्रव्ययोः प्रत्येकं क्रयसाधनत्वप्रतीतौ अपि अमूर्तस्य मूर्तस्य मनुष्य अरुणस्य द्रव्यपरिच्छेदद्वारं विना साक्षात् क्रयसाधनत्वायोगेन योगे परिच्छेद्य योगेन जी परिच्छेद्य द्रव्यान्वय कांक्षार्थ सिद्धेन परिच्छेदेन पार्ष्ठिकेन समभिप्रायहृदैः ये पार्ष्ठिकाः यज्ञायां पृष्ठवर्ती कश्चित् जनः भवति तेन एवम् उच्चार्यते। अभिव्याहृत एकहायनीयद्रव्यान्वयेन आरुण्यविशिष्टम्। तो एकहायनीय एकाः भवति एकदिवसीयः न वा? जी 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 स्वामी। एकहायनीयद्रव्यान्वयेन आरुण्यविशिष्टम् एकहायनी द्रव्यम् तेन किं भवति? गां क्रीणाति। जी गवा तादृश्या गवा सोमं क्रीणाति। जी गां न क्रीणाति, तादृश्या गवा सोमं क्रीणाति। जी तो एकाहायनीयद्रव्यं क्रयसाधनम् इत्येव तेषाम् अभिमतं। तथा च फलतो विशेषाभावाद् अर्थैकत्वे द्रव्यगुणयोः नियमस्य द्रव्यगुणयोर एकैक कर्म्यात् एक कर्म्यात् नियमस्यात् जी इति अरुणाधिकरणसूत्रम् आरुण्यविशिष्टद्रव्यस्य द्रव्यस्य क्रयसाधनत्वविषय विषयता एव व्याख्यायताम्। ये पूर्व पक्ष। जी तो आरुण्य विषय विशिष्टस्य द्रव्यस्येव क्रयसाधनत्व विषयता व्याख्यायताम्। अर्थैकत्वे अरुणाय एकहायन्यैः तु अरुणविशिष्टद्रव्यैका हायनीयद्रव्यबाज्यपदः योः समानाधिकरण्येन अर्थैकत्वे सिद्धे सति अर्थैकत्वे सिद्धे सति द्रव्यगुणयोररुणया इति पदेन विशेषणविशेष्यभावेन संसृष्टतया अभिहितयोः क्रयाख्य एककर्मान्वया विरोधात् अरुणिमनः क्रयसाधनभूतैक एकहायनान्वयनियमः स्यात्। अरुणाधिकरणं सम्पूर्णम् अध्येयम् अस्य कृते यत् केवलम् अस्य अंशमात्रम् उदाहृतम्। जी अनेन इत्थं पूर्वपक्षशङ्का निरस्ता भवति। पूर्वपक्षशङ्का किम्? जी पूर्वपक्षशङ्का आसीत् अभेदः। तत्र व्याकरणनविज्ञानां तु गुणगुणिनोरभेदभ्रमेण नीलशब्दस्य नीलविशिष्टे शक्तिभ्रमेण लाक्षणिकत्वाभिप्रायेण अभेदोपचारेण वा नीलम् उत्पलम् इति व्यवहार इति असिद्धम्। एकथं रामस्वामी महाभाग व्याकरणदिशा एकं पदात् एकं जनः स्वयं पदात् गुणसन्ते अतः नीलशब्दस्य नीलवती द्रव्यवाचकत्वमेव पद एकं वाक्यं तत् गुणवचनेभ्यो मधुपुलुगुष्ठः सर्वत्र मतुप् प्रत्ययः उत्पाद्यते तस्य लुक् क्रियते। नीलिति नीलवान् इत्यर्थः। ततः सामान्यविशेषो भेदान्वयस्य नीलवद्भिन्नः घटः या नीलवद् इति बोधः जायते। अच्छा, अत्रापि मधुप् लोपः इत्यस्य शास्त्रार्थः प्रवर्तते। अस्माकं मते मतुप् प्रत्ययस्य लोपः इति अयमेव अन्तरात् भेदः। तत्र
वैयाकरणानां मते तु गुणगुणेनोरभेदभ्रमः न भवति। नीलशब्दस्य नीलविशिष्टे शक्तिभ्रमेण लाक्षणिकत्वाभिप्रायेण गुणगुणेनोर अभेदोपचारः भवति। तेन नीलोत्पलम् इति व्यवहारः जी, जी, जी। इति असिद्धम्। जी, जी स्वामिप्रद। नीलोत्पलमिति स्वामिप्रद नीलवद् अभिन्नम् उत्पलमिति अभिप्रायः। नीलशब्दस्य नीलवति लक्षणा शक्तिर्वा इति कल्पते स्वामिप्रद। नीलशब्दस्य नीलविशिष्टद्रव्यवाचकत्वम्। जी, जी। अस्माकं मते शक्तिः इत्येषां मते लक्षणा स्वामिप्रद। जी। घटस्य नीलरूपं तद्वा नीलं तु तत् पार्थक्येन व्यधिकरणविवक्षा समानार्थेन नास्ति। तो घटस्य नीलमिति घटस्य नीलत्वम् इत्यर्थः स्वामिप्रद। एवं तत् नीलशब्दः गुणवाचकः इत्यर्थः। यदेतदादित्यस्य लोहित्यं रूपम् इत्यादि लौकिकवैदिकप्रयोगानुसारेण सत्यं। नीलादिशब्दानां गुणमात्रशक्त्यवशं भावे तया एव उक्तरीत्या उक्तरीतिभिः चरितार्थतया गुणविशिष्टे शक्यन्तरकल्पना योगात्। जी, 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 जी स्वामी। ये ये उत्तरपक्षः। ननु तादृशेषु प्रयोगेषु विशिष्टशक्तानां नीलादिपदानां केवले गुणे लक्षणास्तु इति चेत् न तथा असति अरुणया एकायन्या गवा सोमं क्रीणाति। यस्य शास्त्रे तु जातम् अरुणया एकायन्या गवा सोमं क्रीणाति इत्यत्र एकाहन्या अरुणया तत्र विशेषणता एकस्वभाववाचिनां तथा नियमत्र न हि तावता विशेषणवाचिनः सर्वे शब्दाः तद्विशिष्टधर्मपर्यन्ताः इति नियमः सिद्ध्यति। स्वामिप्रद एक एवं च कारिका अस्ति उत्तुरीयः स्वातन्त्र्येन विवक्षितः। यदि कश्चिदपि गुणस्य प्रकटविद्युता उपादीयते तदा तस्य स्वातन्त्र्येण विवक्षा कर्तव्या। यदि तस्य प्रकर्षहेतुता न विवक्षिता अस्ति तथा समानाधिकरणेन न कर्तव्यः। यथा पटस्य तथा उत्तरस्य विवक्षायां स्वातन्त्र्येण विवक्षा अस्ति सर्वदा। गुणः हेतुः स्वातन्त्र्ये यदि स्वातन्त्र्येण विवक्षितः तदा व्यधिकरणमुद्रया तस्य व्याख्यानं नियमाकर्षयति। एवं च अमूर्तस्य अरुणस्य क्रव्यसाधनत्वायोगात् अरुणया क्रीणाति तत्र अरुणं कश्चित् अरुणं नाम कश्चित् तस्य मूर्तिः न भवति। क्रयसाधनत्वायोगात् अरुणया इत्येतद् अगत्य वाक्यभेदेन प्राकरणिककरणभूत सकलद्रव्यान्वयी इति पूर्वपक्षशङ्का अपि निरस्ता भवति। एवं अरुणाधिकरणन्यायसिद्धाौ एव तदवलम्बनः संख्यामुष्ट्यधिकरणन्यायः। अरुणाधिकरणन्यायसिद्धाौ एव तस्य अरुणाधिकरणन्यायस्य सिद्ध्यर्थं ये संख्यामुष्ट्यधिकरणः प्रवर्तते। तस्माद् गुणमात्रवाचिनो नीलादिशब्दा भवन्तु वा तैः द्रव्यपर्यन्ताः। तावता प्रकृते का संगतिः न हि तावता विशेषणवाचिनः सर्वे शब्दाः तद्विशिष्टधर्मपर्यन्ता इति नियमः सिद्ध्यति। प्रकृते का संगति प्रकृते यदस्माभिः नील नील किं नील घटे नैल्यं नीलघट इति व्यवहारे अस्य अरुण इति अरुणाधिकरणस्य का संगति। प्रकृति इति नाम नीलघट इत्यस्मिन्नेव अरुणस्य का संगति। अरुणया एकाह्यन्याः क्रीणाति सोमं क्रीणाति गवा सोमं क्रीणाति अत्र अस्य संगति कथं स्यात्। दृष्टान्ते काचित् वैषम्यम् आशङ्क्यते वादिना। न हि तावता विशेषणवाचिनः सर्वे शब्दाः तद्विशिष्टधर्मपर्यन्ता इति नियमः सिद्ध्यति। तत्र उदाहरणं विशेषणवाचिनां सर्वेषां शब्दानां तद्विशिष्टधर्मपर्यन्तत्वे
तत्र नियमः नास्ति इति इत्यत्र उदाहरणं दीयते। दण्डादिशब्देषु स्वात्मविशिष्टपुरुषादि अनविधायिषु व्यभिचारात्। दण्डादिशब्देषु स्वात्मविशिष्टपुरुषादि अनविधायिषु व्यभिचारात् न च विशेषणतायिकत् स्वभाववाचिना तथा नियमः। प्रपञ्चस्यापि विशेषणत्वनियमः सिद्धिः। ब्रह्म सर्वात्मभूत भूतम् इति व्यवहारे तद्विशेषणस्यापि प्रपञ्चस्य सर्वं ब्रह्मणि इत्यादि व्यवहारे तद्विशेषत्वस्य ब्रह्मा अनवगाही लौकिकव्यवहारे स्वातन्त्र्यस्य च दर्शनात्। न च पृथक् सिद्धधर्मवाचिना तथा नियमः। हस्तादिशब्दानां पर्यन्तत्वादर्शनात् आत्मवियुक्तस्य शरीरिणः शरीरस्य शोषणविशरणादि दर्शनेन आत्मा पृथक् सिद्धिरिव आत्मा अपृथक् सिद्धिरिव आत्मा पृथक् सिद्धि आत्मा पृथक् कथम अस्य विच्छेदः कथम स्यात्। ये सन्ति सर्वमावाग शोषण विशरणादि दर्शनेन आत्मा पृथक् सिद्धिरिव आत्मा पृथक् सिद्धि इति पदं तु आत्मनः पृथक् सिद्धेः यद्वा आत्मा अपृथक् सिद्धिव आत्मा पृथक् सिद्धिरिव शरीरवियुक्तानां हस्तादीनामपि तद्दर्शनेन शरीरा पृथक् सिद्धिः अपृथक् सिद्धि इति अस्य विच्छेदः स्यात्। शोषणविशरणादिदर्शनेन आत्मा पृथक् सिद्धिरिव शरीरवियुक्तानां हस्तादीनामपि तद्दर्शनेन शरीर पृथक् सिद्धिः सिद्ध्यविशेषात् देहादिशब्दानाम् आत्मपर्यन्तत्व अदर्शनात् अदर्शनात् च इत्याशङ्क्याः तस्मादिति। अयमाशयः नीलादिशब्दाः तावत् गुणविशिष्टद्रव्यस्यापि वाचकाः। नीलमुत्पलम् इत्यादि समानाधिकरण व्यवहार दर्शनात् न च मतुर्लोपात् तन्निर्वाहः। मतुर्लोपः अपि सर्वत्र न भवति पदेषु समस्तपदेषु भवति वा द्विदिमावाग मतुर्लोपादेव नीलोत्पलम् इत्यादि समानाधिकरण व्यवहारः भवति। मतुर्लोपानुशासनस्य हि मतुर्लोपेनैव द्रव्याविधानम् इति नाभिप्रायः। शब्दाभावस्य शब्दकार्यकारित्वाभावात् शब्दाभावस्य शब्दकार्यकारित्वाभावः इत्यस्य को अत्र अस्य को अर्थः प्रत्ययलोपे प्रत्ययदर्शनं वा नाभिलुप्तेन स्मृतेन मतुपा तदविधानम् इति तदभिप्रायः। अत्र ये किं भवति प्रत्ययलोपे प्रत्ययदर्शनम् अत्र मतु इत्यस्य लोपे सति अपि तस्य कार्यकारित्वं भवति अथवा कार्यकारित्वं न भवति। लुप्तेन स्मृतेन मतुपा तदविधानम् इति तदभिप्रायः। द्विविधि मतु प्रत्ययलोपे प्रत्ययदर्शनं प्रत्यये मतु प्रत्यये असति अपि तत्र प्रत्ययस्य कार्यं यथावत् भवति। प्रत्ययलोपे प्रत्यय ध्वनि सम प्रत्यय लक्षणं दर्शनं प्रत्ययलोपे प्रत्ययलक्षणं लुप्तेऽपि तदाश्रितं मतुलोपत्यादि लुप्तेऽपि तदाश्रितं कार्यं भवति। भवत्येव नापि लुप्तेन स्मृतेन मतुपा तदविधानम् इति तदभिप्रायः। मतुपलोपस्य सिद्धशब्दान् अन्वाख्यानार्थं सिद्धशब्द अन्वाख्यानार्थं वैयाकरणकल्पितत्वेन वस्तुतः तत्र लुप्तस्य मतुपो अभावात्।
तो अस्य वादिनाः मते मतुप् प्रत्ययः वैयाकरणेन कल्पितो मतुप् लोपः तत्र लुप्ताः मतुपः न भवति प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन तत्र मतुप् नैव भवति तस्मात् मतुपलोपानुशासनेन अपि नीलादिशब्दानां गुणविशिष्टद्रव्यवाचकत्वम् एव सिद्ध्यति मतुश्रवणे तल्लोपानुशासन बलात् तदर्थ प्रत्ययावश्यंभावात् अवश्यंभावी च सति नीलादि शब्दानाम् इव तद् जनकत्व पर्यवसानात् किमर्थं तर्हि मतुप्लोपानुशासन समानाधिकरण व्यवहारादिवैः नीलादि शब्दानां गुणविशिष्ट द्रव्यवाचकत्वं सिद्ध्यति उच्यते तो तावता मतुप् प्रत्ययलोपः अत्र नास्ति प्रत्ययलोपे प्रत्ययलक्षणम् अत्र नास्ति प्रत्यय एव नास्ति इति आशङ्क्यते समानाधिकरणव्यवहारादेव हि नीलादिशब्दानां गुणविशिष्टद्रव्यवाचकत्वं सिद्ध्यति सन्ति नीलादिशब्दाः केवलगुणवाचका अपि तत्र उच्यते सन्ति नीलादिशब्दाः केवलगुणवाचका अपि इत्यनेन नीलादिशब्दाः केवलगुणवाचका अपि कथस्य नीलो गुण इत्यादि व्यधिकरण व्यवहाराणामपि दर्शनात् तथा च यथा गुणविशिष्टद्रव्यवाचिनां नीलादिशब्दानां निष्कृष्टगुणपरत्वविवक्षायां नय्यं नीलत्वं नीलमेति भावप्रत्ययः तथा तेषां निकृष्टगुणवाचिनां द्रव्यपरत्वविवक्षायां मतुप्रत्ययोऽपि भवेत् दृश्यते हि पुण्यपापायसि शब्दानाम् अयं पुरुषः पुण्यः अयं पापः अस्य पुण्यमयस्य पापम् इत्यादि द्विविध व्यवहार दर्शनात् अस्य पुण्यम् अस्य पापः अतः अयं शब्दानाम् अयं पुरुषः पुण्यः अयं पापः इति अत्र धर्माधर्मादिमात्रवाचकत्वेन तद्धर्विपर्यन्तत्वेन च द्विविधानां धर्म अधर्ममात्रवाचकानां धर्विपर्यन्तत्वविवक्षायां पुण्यवान् पापवान् इत्यादि मतुबन्धव्यवहारः तत्रापि तथा अत्रापि तत्प्राप्तौ तद्व्यावृत्त्यर्थं मतुबलोपानुशासनम् तेन द्रव्यपर्यन्ता एव नीलादिशब्दाः द्रव्येषु प्रयोक्तव्या गुणमात्रपर्यवसायिनो अपि अभेदोपचारविवक्षायां प्रयोक्तव्या साक्षात् नीलगुण एव इयं वनिता नीलमेव इति कदापि गुणमात्रपर्यवसितानां द्रव्यपर्यन्तत्वविवक्षायां मतुबन्धो प्रयोगो नास्ति इति सिद्ध्यते तो क्यों जी यथा शिवम मणि जी पठ्यताम् शिवमणि सन्ति निर्गतः वा जी अस्मि स्वामित्रिणः अच्छा तो अत्र नैल्यादिवत् तत्र मतुप् लोप पक्षे वैयाकरणानां पक्षः मतुप् लोपः जी और अस्य उत्तरपक्षः मतुप् प्रत्यय एव नास्ति नास्ति मतुप् प्रत्यय एव नास्ति सिद्धान्ते किं प्राप्तम् अत्रापि प्राप्तो तत्र उदाहरणं दीयते पाप अयं पुरुषः पुण्यः अयं पापः अस्य पुण्यमयस्य पापः इत्यादि द्विविधव्यवहारात् अत्र धर्मित्वपर्यन्तेन द्विविधानां धर्माधर्मवाचकानां धर्मपर्यन्तत्वविवक्षायां पुण्यवान् पापवान् इत्यादि मनुष्यन्त इति मतुबन्त व्यवहारः तो अयं पुरुषः पुण्यः अयं पापः अत्र मतुब्लोपः वर्तते प्रत्ययलोपः तत्रापि तत्प्राप्तौ तद्व्यावृत्त्यर्थं मतुबलोपानुशासनं तेन द्रव्यपर्यन्ता एव नीलादिशब्दाः द्रव्येषु प्रयोक्तव्याः अग्रे पठ्यतां गुणमात्रपर्यवसायिनो अपि अभेदोपचारविवक्षायां प्रयोक्तव्याः यथा साक्षान् नीलगुण एव
अयम वनिता इयं ललिता नील इयं ललिता नीलम जी कदापि गुणमात्र पर्यवसितानां द्रव्यपर्यन्तत्व विवक्षायां मतुबन्त प्रयोगो नास्ति इति सिद्ध्यति। वार्तिककृतापि गुणवचनेभ्यो मतुपो लुक् इत्यनुशासनानन्तरम् इदमेव तस्य प्रयोजनम् उक्तं व्यतिरेकात् व्यतिरेकात् सिद्धमिति चेत् दृष्टो दृष्टो व्यतिरेक इति। दृष्टो अव्यतिरेक इति स्य व्यतिरेकः न दृश्यते अव्यतिरेकात् सिद्धम् गुणवचनेभ्यो मतुबो लुक् इत्यनुशासनात् जी ये तत्र प्रत्ययस्य लुक् श्लुलुपः किं भवति जी संचरणं प्रत्ययस्य लुक् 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 श्लुलुपः इस सूत्रं किं वर्तते द्विवेदीमावाग प्रत्ययस्य लुक् श्लुलुपः प्रत्ययस्य लुक् भवति श्लू भवति लुक् भवति अच्छा अच्छा लुक् श्लु और लुक् भवति लुप् लुक् प्रत्ययस्य लुक् श्लुलुपः जी लुक् श्लू तथा लुक् भवति जी तो लुग् इत्यनुशासनानन्तरम् इदमेव तस्य प्रयोजनम् उक्तम् अव्यतिरेकात् सिद्धं चेत् चेत् दृष्टो अव्यतिरेकः अत्रापि अव्यतिरेकः वर्तते अव्यतिरेकः अव्यभिचारः ततश्च शुक्लादिशब्दैरविधीयमानानां गुणानां गुणव्यभिचारात् गुणिनां सहैवाविधानात् शुक्लादिशब्दशक्त्या एव गुणी अभिधान सिद्धेः मतुप्लोभानुशासनं व्यर्थम् इति शङ्का तृतीया शङ्का मतुब्लोपपक्षे मतुब्लोपानुशासने अत्र शङ्का क्रियते मतुब्लोपानुशासनं व्यर्थम् मतुब्लोपानुशासनं कस्य पक्षः वैयाकरणानां जी वस्त्रस्य शुक्लम् अच्छा वस्त्रस्य शुक्ल इति गुणाभिधानस्य गुणव्यभिचारो दृष्टः अतः केवल गुणम् अभिधायक शब्दस्य द्रव्यपर्यन्तत्व विवक्षायां ततो मतुपि प्राप्ते लुग् अनुशासनम् इति परिहारः। एतेन नीलादिशब्दा गुणमात्रवाचिन एव अभेदोपचारावलम्बनस्तु नीलम् उत्पलम् इत्यादि समानाधिकरण निर्देशो नीलम् एव इयम् इति निर्देशवत् इत्यपि शङ्का निरस्ता। गुणविशिष्ट द्रव्यवाचिनां नीलादिशब्दानां भावे गुणवाचिनां नीलिमादिशब्दानाम् अनिष्पत्ति प्रसंगात् गुणवाचिभ्यो भाव प्रत्ययोत्पत्तौ हि तेषां गुणगत धर्मवाचित्वमेव स्यात् न तु गुणवाचित्वम्। गुणगतधर्मवाचित्वं एव स्यात् न तु गुणवाचित्वम् एतेन एव अभेदभ्रमशक्तिभ्रमाभ्यां पुरा किमुक्तम् आसीत् यत् व्याकरण अनभिज्ञानाम् एव तत्र एवं विधो भ्रमः भवति अभेदभ्रमशक्तिभ्रमाभ्याम् अभेदभ्रमेण और शक्तिभ्रमाभ्यां समानाधिकरण निर्देश निर्वाह पक्षः अपि चोदक्षमः अग्रे पठ्यतां न चायम् अभ्रान्त व्यवहार साधारणो निर्वाह ननु ननु तथापि गुणमात्रवाचकानां नीलादिशब्दानां तद्विशिष्टेषु द्रव्येषु लक्षणया समानाधिकरण व्यवहारः सम्भवति। तत्सम्भवे च न तेषु अपि शक्त्यन्तरं कल्पनीयं गौरवात्। एवं च लक्षणानियमार्थं मतुब्लोपानुशासनम् लक्षणीय परनीलादिशब्दाद् भावप्रत्ययेन नीलिमादिशब्दनिष्पत्तिः इति सर्वं सङ्गच्छते। अरुणाधिकरणन्यायश्चैव समञ्जसो भवति। धर्मिण्यपि शक्त्यङ्गीकारे हि अरुणशब्दस्य तिङ्गाक्षा एकहायनी शब्दसमानाधिकरण स्वारस्येन
धर्म परत्व शंका प्रसज्यते धर्मी परत्व शंका प्रसज्यते। धर्मी परत्व शंका प्रसज्यते उच्यते स्यात् एतदेवं यदि नीलादि यादेतत् उच्यते नाम अस्य पुनः अत्र शंका भवति, शंका क्रियते। वादी यत्र पूर्वपक्षः प्रत्यवस्थितः स्यादेतदेवं यदि नीलादिशब्दानां विशेषक्यङ्गीकारे गौरवं स्यात् जी तन्नास्ति, न तु एवं तदनङ्गीकारे एव गौरवं। नीलादिशब्दानां विषयशक्ति नीलादिशब्दानां विषयशक्त्यङ्गीकारे कश्चित् गौरवविशेषः न भवति। जी न तु एवं तदनङ्गीकार एव गौरवं। नीलादिशब्दानां अङ्गीकारं विना एव तत्र गौरवं भवति। यथा हि तेषां गुणगुणी उभयशक्तिपक्षे गुणमात्रशक्तिपक्षे जो गुणगतो नीलत्वादिरेव प्रवृत्तिनिमित्तम्। जी किन्तु आद्यपक्षे अन्त्यपक्षः किम्? अङ्गीकारपक्षः नीलादिशब्दानां विषयशक्त्यङ्गीकारपक्षः आद्यपक्षे साक्षात् परम्परया वा इति विशेषम् अनवीक्ष्य यत्र यत्र अपृथक् सिद्धाश्रये नीलत्वादिकं वर्तते तत्र सर्वत्रापि नीलादिशब्दप्रवृत्तौ तन्निमित्तं भवति। द्वितीयपक्षः किम्? द्वितीय पक्षे तु अनङ्गीकार यत्र यत्र विषयशक्ति अनङ्गीकारपक्षे जी सुन पठामि सञ्चरणम् आमामाम् विषयशक्त्यनङ्गीकारपक्षे जी द्वितीय पक्षे तु यत्र साक्षात् अपृथक् सिद्धाश्रये वर्तते तत्र तत्प्रवृत्तौ निमित्तम् इति विशेषणीयम् अयो अतः अत्र गौरवं स्पष्टमेव आ- ततश्च लाघवानुगृहीत सिद्धया साक्षात् परंपरया साधारण गुणगत नीलत्वादि आश्रय विषय विषय एकयाचित् एकया या गुणशब्दानां गुणी उभयवाचकत्वे अम् उपतिष्ठति अरुणवाक्ये गुणपरिग्रहे विभक्तेः कृत्मात्मार्थतया शब्दसाधुत्वमात्रतया वैयर्थ्यं स्यात्। गुणिगत करणकारकत्वस्य पदान्तरगत तृतीया विभक्ति लब्धत्वात्। जी न च गुणपरिग्रहेण तद्गत करण कारकत्वार्थतया सार्थकत्वे संभवति वैयर्थ्याङ्गीकारो युक्तः न च द्रव्यैक पिंगाक्ष एकहायनीय पदगत विभक्तिद्वयवत् अरुण अपदगत विभक्तौ गवा अर्थघटित तरीकेन सोमं गृह्णाति सम्पूर्णं वाक्यं स्मर्यते। जी अरुणया पिंगाक्षा एकहायन्या गवां सोमं कृणाति गवा गवा सोमं कृणाति गवा सोमं गवा इत्यस्मिन् तृतीया विभक्ति वर्तते न वा? जी अत्र तृतीया विभक्ति वर्तते। जी पौर्णापदस्य गुणार्थपरिग्रहेण तत्सार्थकत्वसमर्थनसम्भवात् न्यायम् आलोच्य तस्य गुणार्थपरिग्रहः कृतः। तथा च यत्र गुणशब्दे गुणार्थपरिग्रहः लभ्यः तृतीयादिकारकविभक्ति श्रवणम् अस्ति तत्र तदर्थवत्वाय पदान्तरसमानाधिकरणम् अनादृत्य गुणार्थपरिग्रहः यत्र तन्नास्ति विसंगीपस्थौ हि दक्षिणा यत्र तृतीयादि कारकविभक्तिश्रवणं यत्र नास्ति तत्र विसंगी षष्ठौ हि दक्षिणा यस्यो भावी यस्यो भावाग्नि अनुगता भावाग्नि अनुगतौ इत्यादौ च श्रुतसमानाधिकरण्यानादर हेतु अभावात्। अस्मिन् वाक्ये समानाधिकरण्यं यत् समानाधिकरण्यं श्रूयते तस्य अनादरहेतुः नास्ति। तो गुणीयर्थपरिग्रह इति सर्वम् उपपद्यते अनया दिशा शरीरवाचिनो देवमनुष्यब्राह्मणादिशब्दा अपि आत्मपर्यन्ताः। दोनों जी
इत्यादय उपपादयन्ति ततः सर्वं खल्विदं ब्रह्म इति सर्वचिदचित् प्रपञ्चशरीरं ब्रह्म अभिधीयते एतावता व्याख्यातं न च तथा सति शरीरादिशब्दानाम् अपि आत्मपरता स्यादिति वाच्यम् अत्र द्विधा वर्तते द्विधा पक्षः प्रथमे ब्रह्मणः सर्वं खल्विदं ब्रह्म इति पक्षे तु शरीरस्य शरीरम् इन्द्रियाण्यात्मा पञ्चभूतानि सूक्ष्मता प्राणापानादिकं सर्वम् अहमेव चिदात्मा तो तत्र शरीरादीनामपि ब्रह्मत्वं शरीरादीनां ब्रह्मत्वं नास्ति इति न वक्तव्यम् शरीरस्यापि ब्रह्मत्वं केवलं शरीरमात्र Solamente something up. के बीच इति नाम देयः विच्छिन्नं व्याकं सर्वेषु चिन्तयितः भे श्वः विचारे ये सर्वे तुम पत्नी सांग सर्वं सुस्थिता पिता सर्तानि शरीरस्य तुम ब्रह्मप्रियं उन्टवोपरि ते पुरुषः उत्तरपुरुषः इति जी जी सुन Solamente सुन बेल करनी चलिए